अथ अष्टमोऽध्यायः शूत उवाच अथ ते सम्परेताणां श्वानामोदकमीक्षतां दातुं सकृष्णगङ्गायां पुरुस्कृत्य ययुस्त्रियः तेनिनियोदकं सर्वे विलप्य च विषं पुनः आप्लुता हरिपादाब्ज रजः पूत सरिज्वले तत्राशीनं कुरुपतिं धृतराष्ट्रं सहानुजम् गांधारीं पुत्र श्रोकार्तां प्रथां कृष्णां च माधवः शान्तयामास मुनिभिर् हत बन्धुर् सुचार्पितान् भूतेषु कालस्य गतिं द्रसयन्न प्रतिक्रियां साधयित्वा जातशत्रुः स्वं राज्यं कीतवैर्हितं घातयित्वा सतोराज्ञः कचस्पर्शक्षतायुषः याजयित्वा स्वमेधैस्त्वं त्रिभिरुत्तमकल्पकैः तद्यशः पावनं दिक्षु शतमन्योरिबातनोत् आमन्त्र्य पाण्डुपुत्रांश्च शेनै योद्धवसंयुतः दैपायनादिभिर्विप्रैः पूजितैः प्रतिपूजितः गन्तं कृतमतिब्रह्मन् द्वारकं रथमास्थितः उपलेभेऽभिधावस्ति मुत्तरां भयविह्वलाम् उत्तरोवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यां त्वदभयं पश्ये यत्र मित्रुः परस्परम् अभिद्रवति मामीश सरस्तप्ता यशो विभुः कामं दहतु मां नाथ मां मे गर्भो निपात्युतां शूत उवाच उपधार्य वचस्तस्य भगवान् भक्तवत्सलः अपाण्डवमदं कर्तुं द्रोणीरस्त्रमबुध्यत तर्हो बाथ मुनिश्रेष्ठ पाण्डवः पञ्चसायकान् आत्मानोभिमुखान् दीप्ता नालक्ष्यस्त्राण्युपादधुः व्याशनं वीक्ष्य तत्येषा मनन्ये विषयात्मनां सुदर्शनेन शास्त्रेण श्वानां रक्षां व्यधाद्विभुः अन्तस्थः सर्वभूतानामात्मा योगेश्वरो हरिः स्वमायया वृणोद्गर्भं वैराट्यः कुरुतस्तवे यद्यपस्त्रं ब्रह्मशीरस्तमोघं चाप्रतिक्रियं वैष्णवं तेज आसाद्य समसाम्यद्भृगद्बहः मामक्स्थायेतताश्चर्यं सर्वाश्चर्यमयेच्युते य इदं मायया देव्या सृजत्यवतिहन्त्यजः ब्रह्मतेजो विनिर्मुक्त्यै रात्मजेहि सह कृष्णया प्रयाणाभिमुखं कृष्ण मिदमाहापृथा सति कुन्त्युवाच नमस्ये पुरुषं त्वाहद्वामीश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभूताना मन्तर्बर्हिरवस्थितं मायाजवनिकाच्छन्न मज्ञाधोक्षजमव्ययं न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा तथा पारमहंस्यानां मुनीनामामलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दायै नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाग्रये यथा ऋषिकेशखलेन देवकी कंसेन रुद्धादिचिरं सुचार्पिता विमोचिताहं च सहात्मजा विभो तयैव नाथेन मुहुर्विपद्गणात् विशान् महाग्नेः पुरुषाददर्शना दशत्सभाया वनवासकृच्छतः मृधे मृधे नेकमहार तथास्तौ द्रोणस्तत्रश्चास्म हरेर्भिरक्षितः विपदः सन्तु नः स्वस्वस्तत्र तत्र जगद्गुरो भवतो दर्शनं यत्स्या दपूर्ण भवदर्शनं ज्वन्मेश्वर्यसुतश्रीभिरेधमानमदः पुमान् निर्वाहत्या विधातुं वै त्वामा किञ्चन गोचरं नमो किञ्चन वित्ताय निवृत्य गुणवृत्तये आत्मा रामाय शान्ताय केवल्ये पतये नमः मन्ये त्वां कालमीशाना
मना दीनी धन विभुम मन्ये त्वाम कालम ईशाना मना दीनी धनम विभुम शमम चरंतम सर्वत्र भूतानाम यन्मितः कलिः नवेदकश्चेद् भगवांश्चिकीर्सितम् तवेहमानश्यणिनां विडम्बनम् न यस्य कश्चिद् दयितोऽस्ति कहिचिद् देशस्य यस्मिन् बिरसमामतिर्निणाम् जन्म कर्म च विश्वात्मा न यस्य कर्तुरात्मनः तिर्यङ् निशिषु यादहसु तदत्यन्त विडम्बनम् गोप्या ददे त्वयि कृतागसीदामतावद् याते दशाश्रुककलिलाञ्जनसम्भ्रमाक्षम् वक्तं निनीय भयभावनया स्थितस्य सामां विमोहयते वीरपि यद्विवेति केचिदाहुरजं जातं पुण्यश्लोकस्य कीर्तये यदहो प्रिय सान्ववाये मलयश्येव चन्दनम् अपरे वसुदेवस्य देवक्यं याचितोऽभ्यगात् अजस्तमस्य क्षेमाय वधाय च सुरद्विषाम् भारावतारणायान्ये भुवो नाव इवो दधौ सीदस्त्या भूरिभारेण जातो ज्यात्मा भुवार्थितः भवेस्मिन् क्लिश्यमानानामविद्या कामकर्मभिः श्रवणस्मरहार्हाणि करिष्यन्नीति केचन शृण्वन्ति गायन्ति घ्नस्तभीक्ष्णसः स्मरन्ति नन्दंस्तिटभेहितं जनः त एव पश्यन्त चिरेण ताबकं भवप्रबाहो परमं पदाम्बुजम् अपद्यनस्तं स्रकितेहित प्रभो जिहाससि स्वी सुहृदो निजीविनः येषां च चान्यद्भवतः पदाम्बुजात् परायणं राजसुयोजितां हसां केवयं नाम रूपाभ्यां यदुभिः सह पाण्डवः भवौ तो दर्शनं यर्हि ऋषिकानाविवेशितुः नेयं शोभिष्यते तत्र यथेदानीं गदाधर तत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः इमे जनपदः स्मृद्धः सुपक्कौ सविभिरुदः वनाद्रीनद्युदम्भोऽन्तो झेधन्वेतव वीक्षितेः अथ विश्वेश विश्वात्मन् विश्वमूर्ते श्वकेषु मे स्नेहपाशमिमं छिन्दि दृढं पाण्डुषु विष्णुषु त्वयि मेऽन्यविषया मर्तिर्मधुपते सकृत् रतिमुद्वत्यता दध्वा गङ्गे बौघ मुदान्वते श्रीकृष्ण कृष्ण सखवृष्ण्यो सभावनेध्रे राजन्यवंशदहनानपवगवीर्य गोविन्द गोद्विजसुरहार्ति हरावतार योगेश्वरखिलगुरौ भगवन्नमस्ते सूत उवाच पृथयेत्थं कलपदै परिणूतखिलोदयः मन्दं जहास वैकुण्ठो मोहयन्नीव मायया ताम्बाढमित्युपामन्त्र्य प्रविश्य गजसाभयं स्त्रियश्च शपुरं यस्यन् प्रेम्णा राज्ञा निवारितः व्यासादौरीश्वरौहाग्यैः कृष्णो नाद्भूतकर्मणा प्रभो धितौ पीतहाशैर्नाबुध्यत सुचार्पितः आह राजा धर्मसूतश्चिन्तयन् सुहृदाम्बधम् प्राकीतेत्मात्मना विप्रः स्नेहा मोहावसं गतः अहो मे पश्यत ज्ञानं हृदि रूढं दुरात्मनः पारक्येषैव देहस्य बहवो मेक्षो निर्हतः बालद्विज सुरिन्मित्र पित्रे भ्रातृ गुरुद्रुहुः न मे सान्निरयान्मोक्षो झ्यपि वर्षायुतायुतेः नैनो राज्ञः प्रजाभर्तु धर्मयुद्धे वधो दिशाम् इति मेनो तु बोधाय कल्पते शासनं वचः स्त्रीणां मद्धत बन्धूनां द्रोहो योऽसा विहोत्थितः कर्मभिर्गृहमेधीयैर्नाहं कल्पोऽभ्यपोहितं यथा पङ्केन पङ्खाम्बः सुरया वा सुराकृतम्
भूतहत्या तथैवैकां न यज्ञैर्माष्टुमर्हति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कुन्तिस्तुतिर्युधिष्ठिरानुतापो नामष्टमोऽध्यायः।